श्रीमान् वेङ्कटनाथार्य कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। वन्दे तद्रङ्गनाथस्य मान्यं पादुकयोर्युगम् उन्नतानामवनतिः नतानां यत्र चोन्नतिः। वन्दे तद्रङ्गनाथस्य मान्यं पादुकयोर्युगम् उन्नतानाम् अवनतिः नतानां यत्र चोन्नतिः। निःशेषमम्बरतलं यदि पत्रिका स्यात् सप्तार्णवी यदि समेत्यमशी भवित्री। वक्ता सहस्रवदनः पुरुषः स्वयं चेत् लिखेत रङ्गपतिपादुकयोः प्रभावः। वेदोपबृंहणकुतूहलिना निबद्धं विश्वम्भरा श्रुतिभवेन महर्षिणा यत् व्यासेन यच्च मधुसूदनपादरक्षे द्वे चक्षुषी त्वदनुभावमवेक्षितुं नः प्रत्यक्षयन्ति परिशुद्धधियो यथावत् रामायणे रघुपुरन्दरपादरक्षे शश्वत्प्रपञ्चितमिदं परयैव वृत्त्या संक्षेपविस्तरदशासु तवानुभावम् अल्पश्रुतैरपि जनैरनुमीयसे त्वं रङ्गेशपादु नियतं निगमोपगीता सारं तदर्थमुपबृंहयितुं प्रणीतं रामायणं तव महिम्नियतः प्रमाणं तिष्ठन्तु श्रुतयस्ततोऽपि महितं जागर्ति तत्पादुके तत्तादृक्प्रथनाय तावक गुणग्रामाय रामायणं यस्यासीदरविन्दसम्भववधू मञ्जीरशिञ्जारवस्पर्धा दुर्धरपाद बद्धपणितिर्वल्मीकजन्मा कविः भक्तिप्रह्वपुरप्रभञ्जनजटावाटीस नीढस्फुरच्चूडारग्वधवासना परिमळस्त्यानेस्तुमः पादुके रङ्गक्षोणिभृदङ्घ्रिपद्मयुगळी पूर्णप्रपत्तेः फलं निश्चिन्वन्ति विपश्चितशमधना नित्यं यदुत्तंसनं मातर्माधवपादुके तव गुणान् कस्तोतुमस्तोकधीः कोटीरेषु यदर्पणप्रणयिनां सेवाक्षणे स्वर्गिणाम् अन्योन्यं क्षिपतामहं प्रथमिका सम्मर्दकोलाहलम् विश्वक्सेन विहारवेत्रलतिका कम्पश्चिराल्लुम्पति योषिद्भूतदृशन्त्यपोढशकटस्तेमानि वैमानिकस्रोतस्विन्युपलम्भनानि भसितोदञ्चत्परीक्षन्ति च दूत्यादिष्वपि दुर्वचानि पदयोः कृत्यानि मत्वेव यत् धत्ते तत्प्रणयं तदेव चरणत्राणं वृणे रङ्गिणः वन्दे तन्मधुकैटभारिपदयोर्मित्रं पदत्रद्वयं यत्तद्भक्तिभरानतेन शिरसा यत्र क्वचिद् बिभ्रति द्वित्रब्रह्मविनाडिकावधिपदव्यत्यास शङ्खाभरत्रासोत्कम्पदशा विसंस्थूलधृतिस्त्रैविष्टपानां गणः पद्माकान्तपदान्तरङ्गविभवोद्रिक्तं पदत्रं भजे यद्भक्त्या नमतां त्रिविष्टपसतां चूडापदेष्वर्पितं नित्यापीतनखेन्दुदीधितिसुधा सन्दोहम् उच्चैर्वमत्यन्तर्नूनम् अमान्तमन्तिकलसच्चेषा पटच्छद्मना तद्विष्णोः परमं पदत्रयुगलं त्रय्यन्तपर्यन्तगं चिन्तातीतविभूतिकं वितरतु श्रेयांसि भूयांसि नः यद्विक्रान्तिदशा समुत्थितपदप्रस्यन्दिपाथस्विनी सख्येनेव सदा न तस्य तनुते मौळौ स्थितिं शूलिनः अम्बुन्यम्बुनिधेरनन्यगतिभिर्मीनैः कियद्गम्यते क्लेशेनापि कियद्व्यलङ्घिरभसोत्तुङ्गैः प्लवङ्गेश्वरैः विज्ञाता कियती पुनः क्षितिभृतामन्थेन गम्भीरता किं तैः केशवपादुका गुणमहाम्बोधेस्तटस्था वयं
पदकमलरजोभिर्वासिते रङ्गभर्तुः परिचितनिगमान्ते पादुके धारयन्तः अविदितपरिपाकं चन्द्रमुत्तं सयन्ते परिणतभुवनं तत्पद्ममध्यासते वा सकृदपि किल मूर्ध्ना शार्ङ्गिनः पादुके त्वां मनुजमनुवहन्तं देहबन्धव्यपाये उपचरति यथार्हं देववर्गस्त्वदीयः स तु नियमितभृत्यो जोषमास्ते कृतान्तः पदसरसिजमेतत्पादुके रङ्गभर्तुः प्रतिनिधिपदवीं ते गाहते स्वेन भूम्ना तदिदमपरधा चेत्तिष्ठतस्तस्य नित्यं कथमिव विदितार्थस्त्वां भजन्ते महान्तः श्रुतिशिरसि निगूढं कर्मणां चोदितानां त्वदवधिविनिवेशं नाधिगन्तुं क्षमाणां परिहसति मुरारेः पादुके बालिशानां पशुवधपरिशेषान् पण्डितो नाम यज्ञान् जनयितुमलमर्घ्यं दैत्यजत्पादरक्षे नमति महति देवे नाकसिन्धोर्विशीर्णाः मुहुरहि पतिचूडामौलिरत्नाभिघातात् परिणतलघिमानः पाथसामूर्मयस्ते पदसरसिजयोस्त्वं पादुके रङ्गभर्तुः मनसि मुनिजनानां मौलिदेशे श्रुतीनां वचसि च सुकवीनां वर्तसे नित्यमेका तदिदमवगतं ते शाश्वतं वैश्वरूप्यं परिसरविनतानां मूर्ध्नि दुर्वर्णपङ्क्तिं परिणमयसि शौरेः पादुके त्वं सुवर्णं कुहकजनविदूरे सत्पथे लब्धवृत्तेः क्व नु खलु विदितस्ते कोऽप्यसौ धातुवादः बलिमथनविहाराद्वर्धमानस्य विष्णोः अखिलमतिपदद्भिर्विक्रमैरप्रमेयः अवधिमनधिगच्छन् पापराशिर्मदीयः समजनिपदरक्षे सावधिस्त्वन्महिम्ना तटभुवि यमुनायास्तस्थुषि यन्निवेशात् वहति निगमशाखा वैभवं नीपशाखा पदकमलमिदं तत्पादुके रङ्गभर्तुः त्वयि भजति विभूतिं पश्य शाखानुशाखां शिरसि विनिहितायां भक्तिनम्रे भवत्यां सपदि तनुभृतस्ताम् उन्नतिं प्राप्नुवन्ति मधुरिपुपदरक्षे यद्वशेनैव तेषाम् अनितरसुलभं तद्धाम हस्तापचेयं सकृदपि भुवनेऽस्मिन् शार्ङ्गिनः पादुके त्वामुपनिषदनुकल्पैरुत्तमाङ्गैर्दधानाः नरकमिव महान्तो नाकमुल्लङ्घयन्तः परिषदि निविशन्ते प्राक्तनानां गुरूणां शमदमगुणदान्तोदन्तवैदेशिकानां शरणमशरणानां मादृशां माधवस्य पदकमलमिदन्ते पादुके रक्ष्यमासीत् अनुदयनिधनानाम् आगमानां निधानं परिचितपदपद्मां पादुके रङ्गिणस्त्वां त्रिभुवनमहनीयां सादरं धारयन्तः निजशिरसि निलीनं देवि मन्दारमाल्यं निगमपरिमलैस्ते वासयन्तीव देवाः कनकसरिदनूपे कल्पवृक्षस्य भूष्णोः पदकिसलयलग्ना पादुके मञ्जरी त्वं परिणतिमधुराणां या फलानां सवित्री वहसि निगमबृन्दैः सम्पदं षट्पदानां परिकलयसि चेन्मां पद्मवासा निषेव्ये पदकमलयुगे त्वं पादुके रङ्गभर्तुः अविदितनिगमानां नूनम् अस्मादृशानाम् अघटितघटनीते शक्तिराविष्कृता स्यात् श्रुतिशतशिरश्चूडापीडे निपीडयितुं क्षमे दुरितसरितामोघानेतान् अमोघविसर्पिणः
क्रमपरिणमद्वेधश्रेणीशिखामणिघट्टना मशृणिततले रङ्गक्षोणीभृतो मणिपादुके जगज्जननरक्षणक्षपणसङ्गिणो रङ्गिणः पवित्रतममाद्रिये भगवतः पदत्रद्वयं शिवत्वकरणक्षमत्रिदिवसिन्धुसम्बन्धिनं प्रधाव्य चरणं निजं प्रणिदधाति यत्र प्रभुः यदद्वरभुजां शिरः पदयुगं च रङ्गेशितुः दृढं घटयितुं क्षमं भवति शेषशेषित्वतः शिरस्त्रमिदमस्तु मे दुरितसिन्धुमुष्ठिन्धयं कदद्भविहति क्षमं किमपि तत्पदत्रद्वयं समुक्षिपति चेतसि स्थिरनिवेशिता तावकी मुकुन्दमणिपादुके मुहुरुपासना वासना उदर्कपरिकर्कशानुपरिपर्वणा खर्वितान् अनर्थशतगर्भितान् अमरशम्भळि विभ्रमान् विगाहन्ते रङ्गक्षितिपतिपदत्रायिणी सकृद्वहन्तस्त्वामन्तर्विनिहितकुचे लव्यतिकराः मदोद्दामस्तम्बे रमकरटनिर्यन्मधुजरी परीवाहप्रेङ्कद्भ्रमरमुकराम् अङ्गणभुवम् अधिदैवतमापतत्सु कल्पेष्वधिकारं भजतां पितामहानाम् अभिरक्षतु रङ्गभर्तुरेषा करुणाकाचन पादुकामयी नः ध्रुवमिन्द्रियनागशृङ्खला वा निरयद्वारनिवारणार्गला वा अनपायपदाधिरोहिणी वा मम रङ्गेश विहारपादुके त्वं शरणागतसार्थवाहशीलां श्रुतिसीमन्तपदप्रसाधनार्हाम् अधिरङ्गमुपास्महे मुरारेः महनीयां तपनीयपादुके त्वाम् इह ये भवतीं भजन्ति भक्त्या कृतिनः केशवपादुके नियुक्ताः कथयाम्ब तिरोहितं तृतीयं नयनं त्रीणि मुखानि वा किमेषां मधुवैरिपरिग्रहेषु नित्यं क्षमया त्वं मणिपादुके समेता तदपि क्षमसेन किं परेषां त्रिदशाधीश्वरशेखरे निवेशम् द्वितयं प्रतियन्ति रङ्गभर्तुः कतिचित् काञ्चनपादुके शरण्यम् अभयान्वितमग्रिमं करं वा भवती शेखरितं पदाम्बुजं वा भरताश्वसनेषु पादशब्दं वसुधाश्रोत्रसमुद्भवो मुनीन्द्रः पठति त्वयि पादुके ततस्त्वं नियतं रामपददभिन्नभूमा मकुटेषु निविश्य दिक्पतीनां पदमेव प्रतिपद्य रङ्गभर्तुः परिरक्षसि पादुके पदं त्वं क्वनु भिद्येत गरीयसां प्रभावः जगताम् अभिरक्षणे त्रयाणाम् अधिकारं मणिपादुके वहन्त्योः युवयोः परिकल्मकोटिलग्नं चरणद्वन्द्वमवैमि रङ्गभर्तुः पदरक्षिणि वत्सलानि कामं रघुवीरस्य पदाम्बुजादपि त्वं यदसौ भरतस्त्वयांशवत्वात् न पुनस्तादृशमन्वभूद्वियोगम् अभिगम्य मुकुन्दपादुके त्वाम् अपनीता तपवारणैः शिरोभिः हरितां पतयो दुरापम् अन्यैः अनघच्छायम् अवाप्नुवन्ति भोगम् अपहाय सितासितानुपायान् अरविन्देक्षणपादुके महान्तः त्वदनन्यतया भजन्ति वृत्तिं त्वदसाधारणभोगसाभिलाषाः प्रणमन्ति नवाविधेर्विपाकात् ययिमे रङ्गनरेन्द्रपादुके त्वाम् उपजातमनुत्तमाङ्गमेषाम् उभयेषामपि चित्रमुत्तमाङ्गम् तव केशवपादुके प्रभावो मम दुष्कर्म च नन्वनन्तसारे नियमेन तथापि पश्चिमस्य प्रथमेनैव पराभवं प्रतीमः
अस्त्रभूषणतयैव केवलं विश्वमेतदखिलं बिभर्ति यः अक्लमेन मणिपादुके त्वया सोऽपि शेखरतयैव धार्यते रामपादसह धर्मचारिणीं पादुके निखिलपातकच्छिदं वामशेषजगतामधीश्वरीं भावयामि भरताधिदेवतां चूडाकपालव्यतिशङ्गदोषं विमोचयिष्यन्निव विष्णुपद्याः कृतादरः केशवपादरक्षे बिभर्ति बालेन्दुविभूषणस्त्वां त्वयैव नित्यं मणिपादरक्षे राजन्वती सृष्टिरियं प्रजानां स्त्रीराज्यदोषप्रशमाय नूनं निर्दिश्यसे नाथ विशेषणेन बिभर्षि नित्यं मणिपादुके त्वं विश्वम्भरं धाम निजेन भूम्ना तवानुभावश्चुलकीकृतोऽयं भक्तैरजस्रं भवतीं दधानैः परस्य पुंसः पदसन्निकर्षे तुल्याधिकारां मणिपादुके त्वाम् उत्तंसयन्ति स्वयमुत्तमाङ्गैः शेषासमं शेषगरुत्मदाद्याः मुकुन्दपादाम्बुजधारिणि त्वां मोहादनुत्तं सयतां जनानां मूर्ध्निस्थिता दुर्लिपयो भवन्ति प्रशस्तवर्णा वलयस्तदीयाः भूमिश्रुतीनां भुवनस्य धात्री गुणैरनन्ता विपुला विभूत्या स्थिरा स्वयं पालयितुं क्षमानः सर्वं सहा शौरिपदावनित्वं स्थैर्यं कुलक्षोणिभृतां विधत्से शेषादयस्त्वां शिरसा वहन्ति पदप्रसूता परमस्य पुंसः पृथ्वीमहिम्ना मणिपादुके त्वं दैत्यादिपानां बलिनां किरीटा निक्षेपणन्ते यदि नाभ्यनन्दन् रङ्गेशपादावनिरङ्गधाम्नः सोपानतां प्राप्य वहन्त्यमी त्वां शेषो गरुत्मान् मणिपादपीठे त्वं चेति पादावनि विश्वमान्याः तुल्याधिकारा यदि किन्नु सन्तः त्वामेव नित्यं शिरसा वहन्ति परस्य पुंसः परमं पदं तत् बिभर्षि नित्यं मणिपादुके त्वम् अन्यादृशां व्योमसदां पदानि त्वय्यायतन्ते यदिदन्न चित्रं पादौ मुरारे शरणं प्रजानां तयोस्तदेवासि पदावनि त्वं शरण्यतायास्त्वमनन्यरक्षा सन्दृश्यसे विश्रमभूमिरेखा अन्येषु पद्मा कमलासनाद्यैः अङ्गेषु रङ्गाधिपते श्रुतेषु पदावनि त्वाम् अधिगम्य जातं पदं मुरारेरधिदैव तन्नः क्षणं सरोजे क्षणपादुके यः कृतादरः किं कुरुते भवत्याः अकिञ्चनस्यापि भवन्ति शीघ्रं भ्रूकिङ्करास्तस्य पुरन्दराद्याः वहन्ति ये माधवपादुके त्वाम् उह्यन्त एते दिवि निर्विघाताः हंसेन नित्यं शरदभ्रभासा कैलासगौरेण खकुद्मता वा रुद्रं श्रितो देवगणः स रुद्रः पद्मासनं सोऽपि च पद्मनाभं सत्त्वामनन्तो न पुनस्त्वमन्यं कयेष पादावनि ते प्रभावः परस्य धाम्नः प्रतिपादनार्हां वदन्ति विद्यां मणिपादुके त्वां यतस्तवैवाधिगमे प्रजानां दूरीभवत्युत्तरपूर्वमंहः धन्या मुकुन्दस्य पदानुषङ्गात् धनीयता येन समर्चिता त्वं वासस्तदीयो मणिपादरक्षे लक्ष्म्याळकामप्यधरीकरोति पदेन विष्णोः किमुतेतरेषां विसृज्य सङ्गं समुपासते त्वां करोषि तान् किं त्वमपेतकामान् कालेन पादावनि सत्यकामान् अभ्यासयोगेन निगृह्यमाणैः
अन्तर्मुखैरात्मविदो मनोभिः मातस्त्वया गुप्तपदं प्रभावात् अन्वेषयन्त्यागमिकं निधानम् मूर्ध्ना दधानां मणिपादुके त्वाम् उत्तंसितं वा पुरुषं भवत्या वदन्ति केचित् वयमामनामः त्वामेव साक्षाद् अधिदैव तन्नः मूर्ध्ना सतामधस्तात् उपरि च विष्णोः पदेन सङ्घटिताम् अदवीयसीं विमुक्तेः पदवीमवयन्ति पादुके भवतीम् मूर्ध्ना सतामधस्तात् उपरि च विष्णोः पदेन सङ्घटिताम् अदवीयसीं विमुक्तेः पदवीमवयन्ति पादुके भवतीम् इति श्रीकवितार्किकसिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे प्रभावपद्धतिः तृतीया। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। अस्मद्गुरुभ्यो नमः।